हरिः ॐ ॐ विष्णुर्विष्णुर्विष्णुर्हरिर्हरिर्हरिः ॐ नमः परमात्मने श्रीपुराणपुरुषोत्तमस्य विष्णोराज्ञया प्रवर्तमानस्य श्री ब्रह्मणो नित्यप्रार्थे श्री श्वेतवाराकल्पे वैवस्वतमन्वन्तरे अष्टात्रिंशत्तमे कलियुगे कलिप्रथमचरणे जम्बूद्वीपे भरतखण्डे भारतवर्षे आर्यावर्ते देशान्तर्गते पुण्यक्षेत्रे ऋषिकेशक्षेत्रे तपोवने आनन्दधामे आनन्देश्वर महादेव मन्दिरे मासानां मासोत्तमे मासे श्रावणमासे शुक्लपक्षे अष्टम्यां संयुक्तनवम्यां तिथौ अद्य भौमवासरे अमुक नक्षत्रे अमुक योगे अमुक करणे अमुक राशि स्थिते श्री सूर्ये अमुक राशि स्थिते चन्द्र भौम बुध गुरु शुक्र शनि एवं ग्रह विशेष विशिष्टायां सुपुण्यतिथौ मम यजमानः स्वस्थ श्रीमान श्री सिंगल गोत्रोत्पन्नः प्रेमलता राजगढ़िया पुरलिया पश्चिम बंगाल निवासिनः विशेषतः स्वास्थ्य लाभ हेतवे आदौ गुरुपूजनं तदनंतर भगवान आनंदेश्वर शिवलिंगोपरि रुद्राभिषेकर्मणि तदनंतर गोपूजन संकल्पं च अहं करिष्ये। ओम जाग्रतो दूरमुदेति देवं तरुषुतश्च तथैवेति दूरंगमं ज्योतिखां ज्योतिरेकं तन्मे मनः शिवसङ्कल्पमस्तु संकल्प सिद्धिरस्तु। विष्णवे नमः विष्णवे नमः विष्णवे नमः। पृथिव्यां पयो खदीगुपयो दिव्यन्तरिक्षे पयोधाः पयस्वतीः प्रतिसः सन्तु मह्यम्। ॐ नमः सम्भवाय च मयो भवाय च नमः शङ्कराय च महेश्वराय च शिवाय च शिवतराय च ॐ भूर्भुवस्सुः भगवते सां सदाशिवाय नमः। पयस्नानं समर्पयामि पयस्नानं ते शुद्धोदकस्नानं समर्पयामि। हरिः ओं। तदनन्तरं दधिस्नानम्। ॐ दधिक्रावणोऽकारिकं विष्णोरस्वस्य सुरभिनो मुखा करत्प्रणाय गुंखितारिखता। ॐ भूर्भुवस्सुः श्री भगवते सां सदाशिवाय नमः। दधिस्नानं समर्पयामि दधिस्नानं ते पुनः शुद्धोदकस्नानं समर्पयामि भगवते सां सदाशिवाय नमः। तदनन्तरं घृतस्नानम्। ॐ घृतं विमिक्षे घृतमस्य योनिर्घृते सुतो घृतमस्य अनुपदमावह मा दश स्वाहा घृतं मृगवक्ष्यभ्यं मा। ॐ भूर्भुवस्सुः श्री भगवते सां सदाशिवाय नमः। घृतस्नानं ते पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं मधुस्नानं। मधुवापारिताय ते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तु खदेः मधुनक्तमुतो ससु मधुमतपातिवं रज मधुजिहुरस्तु नः पिता श्री भगवते सां सदाशिवाय नमः। मधुस्नानं ते पुनः शुद्धोदकस्नानं समर्पयामि। तदनन्तरं शर्करास्नानम्। ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। ॐ भूर्भुवस्सुः श्री भगवते शाम सदाशिवाय नमः। शर्करास्नानं ते पुनः शुद्धोदकस्नानं समर्पयामि। गङ्गे यमुने सेवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यतां। तदनन्तरं पञ्चामृतस्नानं समर्पयामि। ॐ पञ्चनद्यः सरस्वती मदयन्ति सस्रोतसा सरस्वती तु पञ्चदासो देशे भवत्सरिता। ॐ भूर्भुवस्सुः श्री भगवते सां सदाशिवाय नमः। पञ्चामृतस्नानं ते पुनः शुद्धोदकस्नानं समर्पयामि। गङ्गे यमुने सेवा गोदावरी सरस्वती नर्मदे सिन्धु कावेरी स्नानार्थं प्रतिगृह्यतां। श्री श्याम सदाशिवार्पणमस्तु। हरिः ओं। ॐ केशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। गोविन्दाय नमः। सप्रक्षालनं। ॐ गुरुर्ब्रह्मः गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। वन्दे मूर्धन्यं गुरुं शङ्कररूपिणं यमास्तोऽपि वक्रोऽपि चन्द्रः सर्वत्र वन्दते सद्गुरुदेवाय नमो नमः। ध्यानं समर्पयामि। पाद्यादिविषं पूज्य सर्वोपचारार्थे गन्धाक्षतपत्रपुष्पाणि समर्पयामि। चन्दनं विलेपयामि। त्वां गन्धर्वकनस्त्वां इन्द्रस्त्वां बृहस्पतिः त्वामुखदे सोमो राजा विद्वान् क्षमावमुच्यतः। ॐ भूर्भुवस्सुः भगवान् सद्गुरुदेवाय नमो नमः। चन्दनं विलेपयामि। चन्दनान्ते अक्षतां समर्पयामि। अक्षतान्ते चरणकमलयो दिव्यपुष्पाणि समर्पयामि। धूपम् आग्रहाभ्यां प्रत्यक्षदीपं दर्शयामि। हस्तप्रक्षालनपूर्वकं नैवेद्यम्। ॐ नाभ्यासीदन्तरिक्षगुं शेष्णोर्द्योः समो तथा पद्भ्यां भूमिर्दृशः श्रोत्रा तथा लोका न कल्पयन्नः। ॐ भूर्भुवस्सुः भगवान् सद्गुरुदेवाय नमो नमः। नैवेद्यान्ते आत्मनं जलं समर्पयामि। तदनन्तरं प्रार्थनां कार्येतः। ॐ चन्द्रमा मनसो जातसक्षो सूर्यो अजायत श्रोत्राद्वायुश्च प्राणस्य मुखादग्निरजायत कदलीगर्भसम्भूतं कर्पूरं तु प्रदीपितम् आरात्यकम् अहं कुर्वे पश्य मे वरदो भवः। ॐ भूर्भुवस्सुः भगवान् सद्गुरुदेवाय नमो नमः। विद्यारार्तिक्यं समर्पयामि। विद्यारार्तिक्यान्ते आत्मनीयं जलं समर्पयामि। तदनन्तरं प्रार्थना कारितः। ॐ हंस हंसाय विद्महे परमहंसाय धीमहि तन्नो शत्रुः प्रचोदयात्। अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्री गुरवे नमः। भगवान् सद्गुरुदेवाय नमो नमः। प्रार्थना पूर्वकं नमस्कारान् समर्पयामि। नमस्कारोमि। बोलो सद्गुरुदेव भगवान की जय हो। केशवाय नमः। ॐ नारायणाय नमः। ॐ माधवाय नमः। गोविन्दाय नमः। सत्याय नमः। ॐ भद्रं कर्णे विष्णुयाम देवा भद्रं पश्येमाक्ष भद्रयत्राः। ॐ गावो मे अग्रतः पातु गावो मे सन्तु गावो मे सर्वतः पातु गवां मध्ये वसाम्यहम्। ॐ भूर्भुवस्सुवः भूभ्यो नमः। ध्याये ध्यानं समर्पयामि। जगन्मातायै नमः। शुद्ध्यै नमः। नन्दिन्यै नमः। ध्याये ध्यानं समर्पयामि। पाद्यादिविषं पूज्या सर्वोपचारार्थे गन्धाक्षतपुष्पान् समर्पयामि। चन्दनं विलेपयामि। गन्धद्वारां दुरादृष्टां चतुष्टां करीचिनीं केसरीं सर्वभूतानां तामिहोपविश्यम्। ॐ भूर्भुवस्सुवः भूभ्यो नमः। तदनन्ते अक्षतां समर्पयामि। जगन्मातायै नमः। दिव्यपुष्पाणि चरणकमलयोः समर्पयामि। गौभ्यो नमः। तदनन्तरं हस्तप्रक्षालनपूर्वकं नैवेद्यं नैवेद्यान्ति आत्मेन्द्रं। तदनन्तरम् अखण्डफलं समर्पयामि। ॐ याः फलनीरफला पुष्पाजास्य पुष्पिणीः तिलस्तविप्रसूतास्तान्। ॐ भूर्भुवस्सुवः गोभ्यो नमः। अखण्डफलं समर्पयामि। अखण्डफलां आत्मेन्द्रं समर्पयामि। तदनन्तरं हस्तप्रक्षालनपूर्वकम् आराधिक्यं कालितः। ॐ चन्द्रमः मनसो जातसख्यो सूर्यो जायता श्रोता वायुस्य प्राणस्य मुखारविन्द्रजायता कदलीकरं शम्भूतं कर्पूरं तु प्रदीपितम् आरात्तिकम् अहं कुर्वे पश्यमि परतो भवः। ॐ भूर्भुवस्सुवः भूभ्यो नमः। विद्यारातिक्यं समर्पयामि। विद्यारातिक्यान्ते आत्मनीयं जलं समर्पयामि। तदनन्तरं प्रार्थनाकारितः। गवां दृष्ट्वा नमस्कृत्वा कुर्यात् प्रदक्षिणा। प्रदक्षिणा कृतायेन सप्तद्वीपावसुन्दरः मातरा सर्वभूतानां गावा सर्वसुखप्रदाः बुद्धिम् आकाशां पुंसां नित्यं कार्याप्रदक्षिणः। गोभ्यो नमः। चरणमुखे प्रार्थनापूर्वकं नमस्कारान् समर्पयामि। बोल गौ माता की जय। सद्गुरुदेव भगवान की जय। गंगे मैया की जय। ॐ नमः पार्वती पतये। हर हर महादेव। ॐ विष्णवे नमः। विष्णवे नमः।